दृश्यधीरा अन्वाले भिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदयते दैवन्तदो सुप्तस्य तथैवैरे दूरङ्गमन् ज्योतिखान् ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनेखेणो जग्ने कृण्वन्ति विदधे कुधीराः यदपूर्वम् जक्षमन्तः प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु जत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतम् प्रजासो यस्मान्नरेते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदम् भूतम् भुवनम् भवेत्परिगृहीतममृतेन सर्वम् येन जज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजो घोखे यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तघो सर्वमोतम् प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानेव जन्मनुख्यान्ने